श्रीहरये नमः। श्रीमद्भागवत महापुराणं द्वितीयस्कन्धः। श्रीशुक उवाच वरीयान् येष ते प्रश्नकृतः लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्याधिशयक्परः श्रोतव्याधीनि राजेन्द्र नृणां सन्ति सहस्रशः अपश्यताम् आत्मतत्त्वं गृहेषु गृहमेदिनां निद्रया ह्रियते नक्तं व्यवायेन च वावयः दिवा च अर्थयीह या राजन् कुटुम्बभरणेन वा देह अपत्य कलत्रादिषु आत्मसैन्येषु असत्सु अपि तेषां प्रमत्तः निधनं पश्यन्नपि न पश्यति तस्मात् भारत सर्वात्मा भगवान् ईश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्च इच्छता अभयम् एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः प्रायेण मुनयः राजन् निवृत्ताः विधिनिषेधतः नैर्गुण्यस्थाः रमन्ते स्म गुण अनुकथने हरेः। इदं भागवतं नाम पुराणं ब्रह्म संहितम् अधीतवान् द्वापर आदौ पितुः द्वैपायनात् अहं परिनिष्ठितो अपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानं यद् अधीतवान् यदहं ते अभिदास्यामि महापौरुषिको भवान् यस्य श्रद्धताम् आशो स्यात् मुकुन्दे मतिः सति एतत् निर्विद्यमानानाम् इच्छताम् अकुतोभयं योगिनां नृप निर्णीतं हरेः नाम अनुकीर्तनं किं प्रमत्तस्य बहुभिः परोक्षैः हायनैः इह वरं मुहूर्तं विदितं घटेत श्रेयसे यतः कट्वाङ्गो नाम राजर्षिः ज्ञात्वा यत्थाम् इह आयुषः मुहूर्तात् सर्वम् उत्सृज्य गतवान् अभयं हरिं तवापि एतर्हि कौरव्य सप्ताहं जीवित अवधिः उपकल्पय तत्सर्वं तावद् यत् साम्प्रदायिकम् अन्तकाले तु पुरुषः आगते गतसाध्वसः छिन्द्यात् असङ्गशस्त्रेण स्पृहां देहे अनुयेचतम् गृहात् प्रव्रजितो धीरः पुण्यतीर्थ जलाप्लुतः शुचौ विविक्त आसीनः विधिवत् कल्पित आसने अभ्यसेत् मनसा शुद्धं त्रिवृत् ब्रह्माक्षरं परं मनो यच्चेज्जितश्वासः ब्रह्मबीजम् अविस्मरन् नियच्छेत् विषयेभ्यः अक्षान् मनसा बुद्धिसारथिः मनः कर्मभिः आक्षिप्तं शुभार्थे धारयेत् धिया तत्र एक अवयवं ध्यायेत् अव्युच्छिन्नेन चेतसा मनो निर्विषयं युक्त्वा ततः किञ्चन न स्मरेत् पदं तत्परमं विष्णोः मनो यत्र प्रसीदति रजस्तमोभ्याम् आक्षिप्तं विमूढं मनः आत्मनः यच्चेत् धारणया धीरः हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनः भक्तिलक्षणः आशु सम्पद्यते योग आश्रयं भद्रम् ईक्षतः राजो उवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेत् आशु पुरुषस्य मनोमलं श्रीशुक उवाच जित आसनः जितश्वासः जितसङ्गः जितेन्द्रियः स्थूले भगवतः रूपे मनः सन्धारयेत् धिया विशेषः तस्य देहो अयं स्थविष्टश्च स्थवीयसां यत्र इदं दृश्यते विश्वं भूतं भव्यं भवच्च सत् आण्डकोशे शरीरे अस्मिन् सप्त आवरणसंयुते वैराजः पुरुषः यो असौ भगवान् धारणा आश्रयः पाताళमेतस्य हि पादमूलं पठन्ति पार्ष्णिप्रपदे
रसातलं महातलं विश्वसृजो अथ गुल्फौ तलातलं वै पुरुषस्य जङ्गे द्वे जानुनी सुतलं विश्वमूर्तेः ऊरुद्वयं वितलं च अतलं च महीतलं तज्जगनं महीपतेः नभस्थलं नाभिसरः गृह्णन्ति उरस्थलं ज्योतिरनीकमस्य ग्रीवामहर्वदनं च वै जनर् अस्य तपोरराटिं विदुः आदिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयः बाहवः आहुः उस्राः कर्णौ दिशः श्रोत्रम् अमुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणो अस्य गन्धः मुखम् अग्निरिद्धः द्यौः अक्षिणी चक्षुः अभूत् पतङ्गः पक्ष्माणि विष्णोः अगनि उभे च तद्भ्रूविजृम्भः परमेष्टिधिष्ण्यम् आपो अस्य तालुरस एव जिह्वा छन्दांसि अनन्तस्य शिरः गृह्णन्ति दंष्ट्रायमः स्नेहकलाद्विजानि हासो जन उन्मादकरी च माया दुरन्तसर्गः यद् अपाङ्गमोक्षः व्रीडा उत्तरोष्टः अदर एव लोभः धर्मस्तनः अधर्मपतो अस्य पृष्ठं कः तस्य मेढ्रं वृषणौ च मित्रौ कुक्षिः समुद्राः गिरयः अस्ति संगाः नद्यो अस्य नाड्यः अत तनुरुहाणि महीरुहाः विश्वतनोः नृपेन्द्र अनन्तवीर्यः श्वसितं मातरिश्वा गतिः वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुः अम्बुवाहान् वासास्तु सन्ध्यां कुरु वर्यभूम्नः अव्यक्तमाहुः हृदयं मनश्च चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिम् आमनन्ति सर्वात्मनः अन्तःकरणं गिरित्रम् अश्वतरी उष्ट्रगजाः नखानि सर्वे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनुः मनीषा मनुजः निवासः गन्धर्वविद्याधरचारण अप्सरः स्वरस्मृतिः असुर अनीकवीर्यः ब्रह्माननं क्षत्रभुजः महात्मा विड् ऊरु अङ्घ्रिश्रित कृष्णवर्णः नाना अभिदाभि इज्यगण उपपन्नः द्रव्यात्मकः कर्मविधानयोगः यानसौ ईश्वर विग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यते अस्मिन् वपुषि स्थविष्ठे मनुस्वबुद्ध्या न यतो अस्ति किञ्चेत् सः सर्वधीवृत्ति अनुभूत सर्व आत्मा यथा स्वप्नजन ईक्षित एकः तं सत्यम् आनन्दनिधिं भजेथ न अन्यत्र सज्जेत् यथ आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानवर्णने प्रथमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पुरा धारणया आत्मयोनिः नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्ज इदम् अमोघदृष्टिः यथा अप्ययात् प्राग् व्यवसाय बुद्धिः शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिः ध्यायति धीरपार्थैः परिभ्रमन् तत्र न विन्दते अर्थान् मायामये वासनया शयानः अतः कविः नामसु यावदर्थः स्यात् अप्रमत्तः व्यवसाय बुद्धिः सिद्धे अन्यथा अर्थे न यतेत तत्र परिश्रमं तत्र समीक्षमाणः सत्यां क्षितौ किं कशिपो प्रयासैः बाहौ स्वसिद्धैः उपबर्हणैः किं सति अञ्जलौ किं पुरुदा अन्नपात्रया दिक्वल्कलादौ सति किं दुकूलैः चीराणि किं पतिन सन्ति दिशन्ति भिक्षां नैव अङ्घ्रिपाः परभृतः सरितो अपि अशुष्यन् रुद्धा गुहाः किम्
अजितः अवति न उपसन्नान् कस्मात् भजन्ति कवयः धनदुर्मदान्धान् एवं स्वचित्ते स्वत एव सिद्धः आत्मा प्रियः अर्थः भगवान् अनन्तः तं निर्वृतः नियतार्थः भजेथ संसारहेतु उपरमश्च यत्र कः तां तु अनादृत्य पर अनुचिन्तां ऋते पशून् असतीं नाम युञ्ज्यात् पश्यन् जनं पतितं वैतरण्यां स्वकर्मजान् परितापान् जुषाणं केचित् स्वदेह अन्तर्हृदय अवकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरताङ्गशङ्ख गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायत ईक्षणं कदम्ब किञ्जल्कपिशङ्गवाससं लसन् महारत्न हिरण्मय अङ्गदं स्फुरन् महारत्न किरीटकुण्डलम् उन्निद्रहृत्पङ्कज कर्णिक आलये योगेश्वर आस्थापित पादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नकन्दरम् आम्लानलक्ष्म्या वनमालया आचितं विभूषितं मेखलया अङ्गुलीयकैः महादनैः नूपुरकङ्गणादिभिः स्निग्ध अमल आकुञ्चित नीलकुन्तलैः विरोचमान आनन हासपेशलम् अदीनलीलाहसित ईक्षण उल्लसत् भ्रूभङ्ग सूचित भूरि अनुग्रहम् ईचेत चिन्तामयम् येनम् ईश्वरं यावन्मनोधारणया अवतिष्ठते एकशः अङ्गानि धिया अनुभावयेत् पादादि यावत् हसितं गदाभृतः जितं स्थानम् अपोह्य धारयेत् परं शुध्यति दीहि यथा यावन्न जायेत परावरे अस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावस्तवीयः पुरुषस्य रूपं किया अवसाने प्रयत स्मरेत स्थितं सुखं च आसनम् आश्रितो यतिः यदा जिहासुः हरिम् अङ्गलोकम् यदा जिहासुः इमम् अङ्गलोकं काले च देशे च मनो न सज्जेत प्राणानि यच्चेत् मनसा जित असुः मनस्वबुद्ध्या अमलया नियम्य क्षेत्रज्ञयेतां निनयेत् तम आत्मनि आत्मानम् आत्मनि अवरुद्ध्य धीरः लब्ध उपशान्तिः विरमेत कृत्यात् न यत्र कालः अनिमिषां परप्रभुः कुतो नु देवाः जगतां य ईशिरे न यत्र सत्वं न रजस्तमश्च न वै विकारः न महान् प्रधानं परं पदं वैष्णवमामनन्ति तद् यन्नेति नेति इति अतत् उत्सृच्छवः विसृज्य दौरात्म्यम् अनन्यसौहृदा हृदा उपगुह्य अर्हपदं पदे पदे इत्थं मुनिस्तु उपरमेत् व्यवस्थितः विज्ञानदर्वीर्य सुरन्दित आशयः स्वपार्ष्णिना आपीड्य गुदं ततो अनिलं स्थानेषु षट्सु उन्नमयेत् जितक्लमः नाभ्यां स्थितं हृदि अधिरोप्य तस्मात् उदान गत्या उरसि तं नयेत् मुनिः ततो अनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैः नयेथ तस्मात् भ्रुवोः अन्तरम् उन्नयेथ निरुद्ध सप्त आयतनो अनपेक्षः स्थित्वा मुहूर्त अर्धम् अकुण्ठदृष्टिः निर्भिद्य मूर्धन् विसृजेत् परं गतः यदि प्रयास्य नृप पारमेष्ट्यं वैहायसानाम् उत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सह एव गच्छेत् मनसा इन्द्रियैश्च योगेश्वराणां गतिमाहुः अन्तः बहिः त्रिलोक्याः पवन अन्तरात्मनाम्
न कर्मभिः तां गतिम् आप्नुवन्ति विद्या तपो योगसमाधिभाजां वैश्वानरं याति विहाय सा गतः सुषुम्नया ब्रह्मपतेन शोक्षिषा विदूतकल्को अथ हरेः उदस्तात् प्रयाति चक्रं नृप शैशुमारम् तद्विश्वनाभिं तु अतिवृथ्य विष्णोः अणीयसा विरजेन आत्मना एकः नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधा रमन्ते अतो अनन्तस्य मुख अनलेन दन्दह्यमानं स निरीच्य विश्वं निर्याति सिद्धेश्वरजुष्टधिष्ण्यं यद्वै परार्ध्यं तद् उ पारमेष्ट्यं न यत्र शोकः न जरा न मृत्युः न आर्तिः न च उद्वेग हृदये कुतश्चेत् चित्ततः उदः कृपया अनिदं विदां दुरन्तदुःखप्रभव अनुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयः तेन आत्मना अपो अनलमूर्तिः अध्वरन् ज्योतिर्मयो वायुम् उपेत्य काले वायुवात्मना कं बृहद् आत्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचा एव श्रोत्रेण च उपेत्य नभो गुणत्वं प्राणेन च आकूतिम् उपैति योगी सबूतसूक्ष्म इन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्य गत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेन आत्मना परमात्मानम् उपैति शान्तम् आनन्दमयः अवसाने एतां गतिं भागवतीं गतो यः स वै पुनर्न इह विषज्यते अङ्ग एते श्रुतिः ते नृपवेदगीते त्वया अभिपृष्टेह सनातने च ये वै पुरा ब्रह्मणे आह पृष्टः आराधितः भगवान् वासुदेवः न हि अतो अन्तस्य शिवः पन्था विशतः संसृतौ इह वासुदेवे भगवती भक्तियोगो यथो भवेत् भगवान् ब्रह्मकार्ष्ण्येन त्रिः अन्वीक्ष्य मनीषया तद् अध्यवस्यत् कूटस्थः रतिः आत्मन् यतो भवेत् भगवान् सर्वभूतेषु लज्जितः स्वात्मना हरिः दृश्यैः बुद्ध्यादिभिः द्रष्टा लक्षणैः अनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यः भगवान् नृणाम् पिबन्ति ये भगवतः आत्मनः सतां कथामृतं श्रवणपुटेषु संवृतं पुनन्ति ते विषयविदूषित आशयं व्रजन्ति तच्चरणसरोरुह अन्तिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थावर्णनं नाम द्वितीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच एवमेतत् निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामास्तु यजेत ब्रह्मणस्पतिम् इन्द्रम् इन्द्रियकामस्तु प्रजाकामः प्रजापतीन् देवीं मायां तु श्रीकामः तेजस्कामः विभावसुं वसुकामः वसून् रुद्रान् वीर्यकामो अथ वीर्यवान् अन्न आदिकामस्तु अदितिं स्वर्गकामो अदितेः सुतान् विश्वान् देवान् राज्यकामः साध्यान् संसाधकः विशाम् आयुष्कामः अश्विनौ देवौ पुष्टिकामः इळां यजेत् प्रतिष्ठिकामः पुरुषः रोदसी लोकमातरौ रूप अभिकामः गन्धर्वान् स्त्रीकामः अप्सर ऊर्वशीम् आधिपत्यकामः सर्वेषां यजेत परमेष्टिनं यज्ञं यजेत् यशस्कामः कोशकामः प्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थम् उमां सतीं धर्मार्थम् उत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनान् ओजस्कामः मरुद्गणान् राज्यकामः मनून् देवान् निवृत्तिं तु आभिचरन् यजेत्
कामकामः यजेत सोमम् अकामः पुरुषं परम् अकामः सर्वकामो वा मोक्षकाम उदारदीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावानेव यजताम् इह निःश्रेयस उदयः भगवती अचलः भावः यद्भागवत संगतः ज्ञानं यदा प्रतिनिवृत्त गुण ऊर्मिचक्रम् आत्मप्रसाद उत यत्र गुणेषु असङ्गः कैवल्य सम्मतपथः तु अथ भक्तियोगः को निर्वृतः हरिकथासु रतिं न कुर्यात् शौनक उवाच इति अभिव्याहृतं राजा निशम्य भरतर्षभः किम् अन्यत् पृष्टवान् भूयः वैयासिकीं ऋषिं कविम् एतत् शुश्रूषतां विद्वन् सूत नः अर्हसि भाषितुं कथा हरिकथ उदर्काः सतां स्युः सदसि ध्रुवं स वै भागवतः राजा पाण्डवेयः महारथः बालक्रीडनकैः क्रीडन् कृष्णक्रीडां य आददे वैयासिकिश्च भगवान् वासुदेवपरायणः उरुगाय गुण उदाराः सतां स्युः हि समागमे आयुः हरति वै पुंसाम् उद्यन् अस्तं च यत् असौ तस्य ऋते यत्क्षणः नीतः उत्तमश्लोकवार्तया तरवः किं न जीवन्ति बस्रा किं न श्वसन्ति उत न खादन्ति न मेहन्ति किं ग्रामपशवो अपरे श्वविड् वराह उष्ट्रकरैः संस्तुतः पुरुषपशुः न यत्कर्णपथ उपेतः जातु नाम गदाग्रजः विलेबत उरुक्रमविक्रमान् ये न शृण्वतः कर्णपुटे नरस्य जिह्वा असति दार्दुरिका इव सूत न च उपगायति उरुगायगाताः भारपरं पट्टकिरीटजुष्टम् अपि उत्तमाङ्गं न नमेत मुकुन्दं शावौकरौ न कुरुत सपर्यां हरेः लसत्काञ्चन कङ्कणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोः न निरीक्षतो ये पादौ नृणां तौ द्रुमजन्मबाजौ क्षेत्राणि न अनुव्रजतो हरेः यौ जीवनशवः भागवत अङ्घ्रिरेणुं न जातु मर्त्यः अभिलभेत यः तु श्रीविष्णुपद्यामनुजः तुलस्याः श्वसन् शवः यस्तु न वेदगन्धं तद् अश्मशारं हृदयं बत इदं यद् गृह्यमाणैः हरिनामधेयैः न विक्रियेत अथ यदा विकारः नेत्रे जलं गात्ररुहेषु हर्षः अथ अभिदेहि अङ्गमनो अनुकूलं प्रभाषसे भागवतप्रधानः यदा वैयासिकिः आत्मविद्या विशारदः नृपतिं साधु पृष्टः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः। अथ चतुर्थोऽध्यायः। सूत उवाच वैयासिकेः इति वचः तत्त्वनिश्चयमात्मनः उपधार्य मतिं कृष्णे औत्तरेयः सतीं ददात् आत्मा जाया सुत आघार पशु द्रविण बन्धुषु राज्ये च अविकले नित्यं विरूढां ममतां जहौ पप्रच्छ च इममेव अर्थं यन्मां पृच्छत सत्तमाः कृष्णानुभावश्रवणे श्रद्धदानः महामनाः संस्थां विज्ञाय सन्न्यस्य कर्म त्रैवर्गिकं च यत् वासुदेवे भगवती आत्मभावं दृढं गतः। राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तव अनघ तमो विशीर्यते मह्यं हरेः कथयतः कथां भूय एव विवित्सामि भगवानात्ममायया यथा इदं सृजते विश्वं दुर्विभाव्यम् अधीश्वरैः यथा गोपायति विभुः यथा सम्यच्छते पुनः यां यां शक्तिम् उपाश्रित्य पुरुषक्तिः परपुमान् आत्मानं क्रीडन् करोति विकरोति च नूनं भगवतः ब्रह्मन् हरेः अद्भुतकर्मणः दुर्विभाव्यमिव आभाति कविभिः च अपि चेष्टितं यथा गुणांस्तु प्रकृतेः युगपत् क्रमशोऽपि वा विभाति भूरिशः तु एकः कुर्वन् कर्माणि जन्मभिः विचिकित्सितम् एतन्मे ब्रुवीतु
भगवान् यथा शाब्दे ब्रह्मणि निष्णातः परस्मिंश्च भवान् खलु सूत उवाच इति उपामन्त्रितः राज्ञा गुण अनुकथने हरेः हृषीकेशम् अनुस्मृत्य प्रतिवक्तुं प्रचक्रमे। श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सद् उद्भवस्थाननिरोधलीलया गृहीतशक्तित्रितयाय देहिनाम् अन्तर्भवाय अनुपलक्षितवर्त्मने भूयो नमः सद्वृजिनच्छिदे असताम् असंभवाय अखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस्येव आश्रमे व्यवस्थितानाम् अनुमृग्य दाशुषे नमो नमस्ते अस्तु ऋषभाय सात्वतां विदूरकाष्ठाय मुहुक्कुयोगिनां निरस्तसाम्य अतिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः। यत्कीर्तनं यत्स्मरणं यदीक्षणं बन्धनं यत् श्रवणं यद् अर्हणं लोकस्य सद्यः विधिनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। विचक्षणाः यच्चरण उपसादनात् सङ्गव्यदुष्य उभयतः अन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमाः तस्मै सुभद्रश्रवसे नमो नमः। तपस्विनः दानपराः यशस्विनः मनस्विनः मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः। किरातहूण आन्ध्र पुलिन्दपुल्कसा आभीरकङ्का यवनाकसादयः ये अन्ये च पापाः आश्रयाः शुद्ध्यन्ति तस्मै प्रभविष्णवे नमः। स एष आत्मा आत्मवतामधीश्वरः त्रयीमयः धर्ममयः तमोमयः गतव्यलीकैः अजशङ्करादिभिः वितर्क्य लिङ्गः भगवान् प्रसीदतां श्रियपतिः यज्ञपतिः प्रजापतिः धियांपतिः लोकपतिः धरापतिः पतिः गतिश्च अन्धकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः यद् अङ्घ्रि अभिध्यानसमाधि दौतया धिया अनुपश्यन्ति हि तत्त्वम् आत्मनः वदन्ति च एतत् कवयः यथा रुचं समे मुकुन्दः भगवान् प्रसीदतां प्रचोदिता येन पुरा सरस्वती वितन्वता अजस्य सतीं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किल आस्यतः समे ऋषीणां ऋषभः प्रसीदतां भूतैः महद्भिः य इमाः पुरो विभुः निर्मायशेते यद् अमूषु पूरुषः भुङ्क्ते गुणान् षोडशात्मकः सो कृषीश्च भगवान् वचांसि मे। नमस्तस्मै भगवते वासुदेवाय वेदसे पपुः ज्ञानमयं सौम्याः यन्मुखाम्बुर्ह आसवम् एतदेव आत्मभूः राजन् नारदाय विपृच्छते भेदगर्भः अभ्यदात् साक्षात् यदाह हरिः आत्मनः। इति श्रीमद्महापुराणे भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे चतुर्थोऽध्यायः। श्रीहरये नमः। अथ पंचमोऽध्यायः। नारद उवाच देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनं यद्रूपं यद् अधिष्ठानं यतः सृष्टिम् इदं प्रभो यत्संस्थं यत्परं यच्च तत्त्वं वद तत्त्वतः सर्वं हि एतद् भवान् वेद भूत भव्य भवत्प्रभुः कर आमलकवत् विश्वं विज्ञान अवसितं तव यद्विज्ञानः यद् आधारः यत्परः त्वं यद् आत्मकः एकः सृजसि भूतानि भूतैः एव आत्ममायया आत्मन् भावयसेतानि न पराभावयन् स्वयम् आत्मशक्तिम् अवष्टभ्य ऊर्णनाभि इव अक्लमः न अहं वेद परं हि अस्मिन् न अपरं न समं विभो नामरूपगुणैः भाव्यं सदसत् किञ्चिदन्यतः स भवान् अचरद् घोरं यत्तपः सुसमाहितः तेन खेदयसे दः त्वं पर आशंकां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वरः जानीहि यथा एव इदम् अहं बुध्यते अनुशासितः। ब्रह्मोवाच सम्यक् कारुणिकस्य इदं वत्स ते विचिकित्सितं यदहं चोदितः सौम्य भगवद्वीर्यदर्शने न अनृतं तव तच्चापि यदा मां प्रब्रवीषि भोः अविज्ञाय परं मत्तः एतावत्
त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयामि अहं यथा अर्कः अग्निर्यथा सोमः यथा रुक्षग्रहः तारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातुम् ईक्षापते अमुया विमोहिताः विकत्तन्ते मम अहम् इति दुर्दियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्म न च अन्यः अर्थो अस्ति तत्त्वतः नारायणपरा वेदाः देवाः नारायणाङ्गजाः नारायणपरा लोकाः नारायणपरामाकाः नारायणपरो योगः नारायणपरं तपः नारायणपरं ज्ञानं नारायणपरा गतिः तस्यापि द्रष्टुः ईशस्य कूटस्थस्य अखिलात्मनः सृज्यं सृजामि सृष्टो अहम् ईक्ष्या एव अभिचोदितः सत्त्वं रजस्तम इति निर्गुणस्य गुणाः त्रयः स्थिति सर्ग निरोधेषु गृहीताः मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रिया आश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एव भगवान् लिङ्गैः त्रिभिः येभिः अदोक्षजः अलक्षितगतिः ब्रह्मन् सर्वेषां मम च ईश्वरः कालं कर्म स्वभावं च मायेशः मायया स्वया आत्मनि यदृच्छया प्राप्तं विबुभूषुः उपाददे कालाद् गुणव्यतिकरः परिणामः स्वभावतः कर्मणः जन्म महतः पुरुष अधिष्ठितात् अभूत् महतस्थो विकुर्वाणात् रजसत्त्व उपबृंहितात् तमप्रधानस्तु अभवत् द्रव्यज्ञानक्रियात्मकः स अहङ्कार इति प्रोक्तः विकुर्वन् समभूत्त्रिधा वैकारिकस्थैजसश्च तामसश्च इति यद्विधा द्रव्यशक्तिक्रियाशक्तिः ज्ञानशक्तिः इति प्रभो तामसादपि भूतादेः विकुर्वाणात् अभूत्नवः तस्य मात्रा गुणः शब्दः लिङ्गं यद्द्रष्ट दृशयोः नभसो अथ विकुर्वाणात् अभूत् स्पर्शगुणो अनिलः पर अन्वयात् शब्दवांश्च प्राणवोजस्सहो बलं वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपत्यत् तेजो वै रूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणात् आसीद् अम्बो रसात्मकं रूपवत् स्पर्शवच्च अम्बोः घोषवच्च पर अन्वयात् विशेषस्तु विकुर्वाणात् अम्बसः गन्धवानभूत् पर अन्वयात् रसस्पर्श शब्दरूप गुण अन्वितः वैकारिकात् मनोजज्ञे देवाः वैकारिकाः दश दिग्वार्ता अर्कप्रचेतः अश्वी वह्नि इन्द्र उपेन्द्रमित्रकाः तैजसातो विकुर्वाणात् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिः बुद्धिप्राणश्च तेजसौ श्रोत्रं त्वक् घ्राण दृग् जिह्वा वाग्दोः मेढ्र अङ्घ्रिपायवः एते असङ्गताः भावाः भूत इन्द्रियमनोगुणाः यदा आयतननिर्माणे न शेकुः ब्रह्मवित्तम तदा संहत्य च अन्योन्यं भगवत्शक्तियोचोदिताः सदसत्सत्त्वम् उपादाय च उभयं ससृजुः हि अधः वर्षपूगसहस्रान्ते तद् अण्डम् उदकेशयं कालकर्मस्वभावस्थः जीवः अजीवम् अजीवयत् स एव पुरुषः तस्मात् दण्डं निर्भिद्य निर्गतः सहस्र ऊरु बाहु अक्षः सहस्र आननशीर्षवान् यस्य इह अवयवैः लोकान् कल्पयन्ति मनीषिणः कक्ष्यादिभिः अदप् सप्त ऊर्ध्वं जगनादिभिः पुरुषस्य मुखं ब्रह्म क्षेत्रम् एतस्य बाहवः ऊर्वोः वैश्यः भगवतः पद्भ्यां शूद्रो अभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोको अस्य नाभितः ह्रदा स्वर्लोकः उरसा महर्लोकः महात्मनः ग्रीवायां जनर्लोकश्च तपर्लोकः स्तनद्वयात् मूर्धभिः सत्यलोकः तु ब्रह्मलोकः सनातनः
तत्कट्यां च अतलं क्लृप्तं ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्गाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलतः इति लोकमयः पुमान् भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्नि इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः। श्रीहरये नमः। अथ षष्ठोऽध्यायः। ब्रह्मोवाच वाचा मन्ये हे मुखं क्षेत्रं छन्दसां सप्तधातवः हव्य कव्य अमृत अन्नानां जिह्वा सर्वरसस्य च सर्व असूनां च वायोश्च तन्नासे परम अयने अश्विनोः ओषधीनां च घ्राणो मोदप्रमादयोः रूपाणां तेजसां चक्षुः दिवः सूर्यस्य च अक्षिणी कर्णौ दिशां च तीर्थानां श्रोत्रम् आकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनं त्वक् अस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि रोमाणि उद्भिज्य जातीनां यैः वा यज्ञस्तु संवृतः केशश्मश्रु नखानि अस्य शिलालोह अभ्रविद्युतां बाहवो लोकपालानां प्रायशः क्षेमकर्मणां विक्रमः भुवः स्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेः चरण आस्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसः शिष्ण उपस्तस्तु प्रजाति आनन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसायाः निवृत्तेः मृत्योः निरयस्य गुदस्मृतः पराभूते अधर्मस्य तमसश्चापि पश्चिमः नाढ्यो नदनदीनां तु गोत्राणाम् अस्ति संहितः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसां हृदयं मनसः पदं धर्मस्य मम तुभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्य आत्मापरायणम् अहं भवान् भवश्चैव थ इमे मुनयोः अग्रजाः सुर असुरनराः नागाः खगामृगसरीसृपाः गन्धर्व अप्सरसो यक्षाः रक्षो भूतगणउरगाः पशव पितरसिद्धाः विद्याद्राः चारणाद्रुमाः अन्ये च विविधा जीवाः जलस्थलनभौकसः ग्रहऋक्षकेतवः तारातडितः स्तनयित्नवः सर्वं पुरुष एव इदं भूतं भव्यं भवच्चयत् तेन इदम् आवृतं विश्वं वितस्तिम् अधितिष्ठति स्वधिष्ण्यं प्रतपन् प्राणः बहिश्च प्रतपति असौ एवं विराजं प्रतपन् तपति अन्तर्बहिः पुमान् सो अमृतस्य अभयस्य ईशः मर्त्युम् अन्नं यद् अत्यगात् महिमा येष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसः स्थितिपदो विदुः अमृतं क्षेमम् अभयं त्रिमूर्धो अध्यायि मूर्धसु पादाः त्रयः बहिश्च आसन् अप्रजानां य आश्रमाः अन्तस्त्रिलोक्यास्तु अपरः ग्रहमेधो बृहद्व्रतः श्रुति विचक्रमे विश्वक स अनशने उभे यद् अविद्या च विद्या च पुरुषस्तु उभय आश्रयः यस्माद् अंडं विराज्यज्ञे भूत इंद्रिय गुणात्मकः तद् द्रव्यम् अत्यगात् विश्वं गोभिः सूर्यैव आतपन यदा अस्य नाभ्यात् नलिनात् अहम् आसं महात्मनः न अविदं यज्ञसंवारान् पुरुष अवयवात् ऋते तेषु यज्ञस्य पशवः स वनस्पतयः कुशाः इदं च देवयजनं कालश्च उरुगुण अन्वितः वस्तूनि ओषधयः स्नेहाः रसलोहं मृतः जलं रुचः यजूंषि सामानि चातुर्होत्रं च सत्तम नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवता अनुक्रमः कल्पः संकल्पः तन्त्रमेव च गतयः मतयः श्रद्धाः प्रायश्चित्तं समर्पणं पुरुष अवयवैः एते संभाराः संवृता मया इति संवृतसंभारः पुरुष अवयवैः अहं तमेव पुरुषं यज्ञं तेन एव अयजम् ईश्वर
ईश्वरं ततस्ते भ्रातरः इमे प्रजानां पतयः नव अयजन् व्यक्तम् अव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयो अपरे पितरो विबुधाः दैत्याः मनुष्याः क्रतुभिः विभुं नारायणे भगवती तदिदं विश्वम् आहितं गृहीतमाया उरुगुणः सर्गादौ अगुणः स्वतः सृजामि तन्नियुक्तो अहं हरोः हरः हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्ति दृक् इति ते अभिहितं तात यथा इदम् अनुपृच्छसि न अन्यद् भगवतः किञ्चित् भाव्यं सदसत् आत्मकं न भारती मे अङ्गमृषा उपलक्ष्यते न वै क्वचित् मे मनसः मृषा गतिः न मे हृषीकाणि पतन्ति असत्पथे यन्मे हृदा औत्कण्ठ्यवता धृतो हरिः सो अहं सम आम्नायमयः तपोमयः प्रजापतीनाम् अभिवन्दितः पतिः आस्ताय योगं निपुणं समाहितः तं न अद्य गच्छं यतः आत्मसंभवः नतो अस्मि अहं तच्छरणं समीयुषां भवच्चिदं स्वस्ति अयनं सुमङ्गलं यो हि आत्ममाया विभवं स्म पर्यगात् यथा नभः सुअन्तम् अथ अपरे कुतः न अहं न यूयं यदृतां गतिं विदुः न वामदेवः किमुत अपरे सुराः तन्मायया मोहितबुद्धयः तु इदं विनिर्मितं च आत्मसमं विचक्ष्महे यस्य अवतारकर्माणि गायन्ति हि अस्मदादयः नायं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यः पुरुषः कल्पे कल्पे सृजति अजः आत्मा आत्मनि आत्मना आत्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक् सम्यक् अवस्थितं सत्यं पूर्णम् अनाद्यन्तं निर्गुणं नित्यम् अद्वयं ऋषे विदन्ति मुनयः प्रशान्त आत्मा इन्द्रिय आशयाः यदा तदेव असत् तर्कैः तिरोधीयेत विप्लुतम् आद्य अवतारः पुरुषः परस्य कालस्वभावः सतसत्मनश्च द्रव्यं विकारः गुण इन्द्रियाणि विराट् स्वराट् स्तास्नुश्चरिष्णुभूम्नः अहं भवः यज्ञः इमे प्रजेशाः दक्षादयः ये भवदादयश्च स्वर्लोकपालाः खगलोकपालाः नृलोकपालाः तललोकपालाः गन्धर्वविद्याधरचारण ईशाः ये यक्ष रक्ष उरगनागनाथाः ये वा ऋषीणां ऋषवाः पितॄणां दैत्येन्द्रसिद्धेश्वर दानवेन्द्राः अन्ये च ये प्रेतपिशाचभूत कूष्माण्ड यादो मृगपक्षी अधीशाः यत्किञ्च लोके भगवन्महस्वत् ओजस्सहस्वत् बलवत् क्षमावत् श्रीह्री विभूति आत्मवत् अद्भुत अर्णं तत्त्वं परं रूपवत् अस्वरूपं प्राधान्यतः यान् ऋषे आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषाय शोषान् अनुक्रमिष्येते इमान् सुपेशान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे षष्ठोऽध्यायः श्रीहरये नमः। अथ सप्तमोऽध्यायः ब्रह्मोवाच यत्र उद्यतः क्षितितल उद्धरणाय बिभ्रत् क्रौडीतनुं सकलयज्ञमयीम् अनन्तः अन्तर्महार्णवे उपगतम् आदिदैत्यं तं दंश्रया अद्रिमिव वज्रधरः ददार जातः रुचेः अजनयत् सुयमान् सुयज्ञ आकूति सूनुः अमरान् अथ दक्षिणायां लोकत्रयस्य महतीम् अहरत् यदा आर्तिं स्वायम्भुवेन मनुना हरिः इति अनूक्तः यज्ञे च कर्दमगृहे द्विज देवहूत्यां स्त्रीभिः समं नवभिः आत्मगतिं स्वमात्रे ऊचेयया आत्मशमलं गुणसङ्गपङ्खम् अस्मिन् विधूय कपिलस्य गतिं प्रपेदे अत्रेः अपत्यम् अभिकाङ्क्षत आह तुष्टः दत्तो मया अहमिति यद्भवान् स दत्तः यत्पादपङ्कजपराग पवित्रदेहा योगरुद्धिम् आपुः उभयीं यद् ऊह इह हेहया अद्याः
तप्तं तपो विविधलोकशुश्रूषया मे आदौ सना स्वतपसः स चतुस्सनो अभूत् प्राक्कल्पसम्प्लव विनष्टम् इह आत्मतत्त्वं सम्यक् जगाद मुनयः यद् अचक्षत आत्मन् धर्मस्य दक्ष दुहितरि अजनिष्ठमूर्त्यां नारायणः नर इति स्वतपप्रभावः दृष्ट्वा आत्मनः भगवतः नियम अवलेपं द्रव्यः तु अनङ्गपृतना घटितुं न शेकुः कामं दहन्ति कृतिनः ननु रोषदृष्ट्या रोषं दहन्तमुत तेन दहन्ति असह्यं सो अयं यद् अन्तरम् अलं प्रविशन् बिभेति कामः कथं नु पुनः अस्य मनश्रयेथ विद्धः सपत्नी उदितपत्रिभिः अन्ति राज्ञः बालोऽपि सन् उपगत तपसेवनानि तस्मै अदा ध्रुवगतिं गृणते प्रसन्नः दिव्यास्तुवन्ति मुनयः यद् उपरि अधस्तात् यद्वेनम् उत्पतगतं द्विजवाक्यवज्र विप्लुष्टपौरुषगं निरये पतन्तं त्रात्वा अर्तितः जगति पुत्रपथं च लेभे दुग्धावसूनिवसुधा सकलानि येन नाभेः असौ ऋषभ आस सुदेवि सूनुः यो वै चचार समदृक् जडयोगचर्यां यत्पारमहंस्यं ऋषयः पदम् आमनन्ति स्वस्थप्रशान्तकरणः परिमुक्तसङ्गः सत्रे मम आस भगवान् हयशीर्षः साक्षात् स यज्ञपुरुषः तपनीयवर्णः छन्दोमयः मकोमयः अखिल देवतात्मा वाचो बभूव उशतीः श्वसतो अस्य नस्तः मत्स्यः युगान्तसमये मनुना उपलब्धः क्षोणीमयः निखिलजीवनिकायकेतः विस्रंसित अनुरुभये सलिले मुखात्मे विस्रंसितान् उरुभये सलिले मुखान्मे आधाय तत्र विजहारः वेदमार्गान् मत्स्यो युगान्तसमये मनुना उपलब्धः क्षोणीमयः निखलजीव निकायकेतः विस्रंसितान् उरुभये सलिले मुखात्मे आधाय तत्र विजहारः वेदमार्गान् क्षीर उददौ अमरदानवयूतपानाम् उन्मत्नताम् अमृतलब्धये आदिदेवः पृष्ठेन कच्छपवपुः विददार गोत्रं निद्राक्षणः अद्रिपरिवर्तकषाणकण्डूः त्रैविष्टप उरुभयः स नृसिंहरूपं कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकराळवक्त्रं दैत्येन्द्रमाशु गदया अभिपतन्तमारात् ऊरौ निपात्य विददार नखैः स्फुरन्तम् अन्तःसरसि उरुबलेन पदे गृहीतः ग्राहेण यूतपतिः अम्बुजहस्त आर्तः आह इदम् आदिपुरुष अखिललोकनाथ तीर्थश्रवः श्रवणमङ्गलनामधेय श्रुत्वा हरिः तम् अरणार्थिनम् अप्रमेयः चक्रायुधः पतकराजभुज अधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्मात् हस्ते प्रगृह्य भगवान् कृपया उज्जहार ध्यायान् गुणैः अवरजो अपि अदितेः सुतानां लोकान् विचक्रमे इमान् यद् अथ अधियज्ञः श्मावामनेन जगृहे त्रिपदच्छलेन याञ्छामृते पतिचरन् प्रभुभिः न चाल्यः न अर्थो बलेः अयं मुरुक्रमपादशौचम् आपश्यिका धृतवतः विबुधाधिपत्यं यो वै पतिश्रुतं वृधे न चिकीर्षत् अन्यत् आत्मानम् अङ्गशिरसा हरये अभिमेने तुभ्यं च नारदवृषं भगवान् विवृद्ध भावेन साधु परितुष्टः उवाच योगं ज्ञानं च भागवतम् आत्मतत्त्वदीपं यद्वासुदेव शरणाः विदुः अंजसा एव चक्रं च दिक्षु अविहितं दशसु स्वतेजः मन्वन्तरेषु मनुवंशधरः बिभर्ति दुष्टेषु राजसु दमं व्यदात् स्वकीर्तिं सत्ये त्रिपृष्ट उशतीं प्रदयंश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिः नाम्ना नृणां पुरुरुजां रुज आशु हन्ति यज्ञे च भागम् अमृतायुः अवावरुन्ध आयुश्च वेदम्
अनुशास्ति अवतीर्य लोके क्षत्रं क्षयाय विधिना उपभृतं महात्मा ब्रह्मदृक् उञ्जितपथं नरक आर्तिलिप्सु उद्हन्ति असौ अवनिकण्टकम् उग्रवीर्यः त्रिसप्त कृत्वा उरुदार परश्वदेन अस्मत्प्रसादसुमुखः कलया कलेशः इक्ष्वाकुवंशः अवतीर्य गुरोः निदेशे तिष्ठन्वनं स दयित अनुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मै अदात् उदधि रूढभय अङ्गवेपः मार्गं सपदि आरिपुरं हरवद्दिदक्षोः दूरे सुहृत्मथितरोष सुषोणदृष्ट्या तातप्यमान मकर उरग नक्रचक्रः वक्षस्थलस्पर्श रुग्णमहेन्द्रवाह दन्तैः विडम्बित ककुब्जुष ऊढहासं सद्यो असुभिः सह विनेष्यति दारहर्तुः विस्फूर्जितैः धनुष उच्चरतो अधिसैन्ये भूमेः सुरयितरवरूत विमर्दितायाः क्लेशव्ययाय कलया सितकृष्णकेशः जातः करिष्यति जन अनुपलक्ष्य मार्गः कर्माणि च आत्ममहिमा उपनिबद्धनानि तोकेन जीवहरणं यद् उलूकिकायाः त्रैमासिकस्य च पदा शकटो अपवृत्तः यद्रिङ्गत अन्तर्गतेन दिवि स्पृशः वा उन्मूलनं तु इतरता अर्जुनयोः न भाव्यं यद्वै व्रजे व्रजपशून् विशतोयपीतान् पालांस्तु अजीवयत अनुग्रहवृष्ट्या तत्श्रद्धये अतिविषवीर्य विलोलजिह्वम् उच्चाटयिष्यत् उरगं विहरन् हृदिन्यां तत्कर्म दिव्यमिव निशयानं दावाग्निना शुचिवने परिदह्यमाने उन्नेष्यति वज्रमतो अवसित अन्तकालं नेत्रे पिधाय सबलः अनधिगम्य वीर्यः गृह्णीत यद्यद् उपबन्धम् अमुष्य माता शुल्बं सुतस्य न तु तत्तद् अमुष्य माति यज्जृम्भतो अस्य वदने भुवनानि गोपी संवीच्य शङ्कितमनाः प्रतिबोधिता आसीत् नन्दं च मोक्ष्यति भयात् वरुणस्य पाशात् गोपान् बिलेषु प्रहितान् मयसूनुना च अन्हि आपृतं निशीशयानम् अतिश्रमेण लोकं विकुण्ठम् उपनेष्यति गोकुलं स्म गोपैः मके प्रतिगते वज्र विप्लवाय देवे अभिवर्षति पशून् कृपया रिरुक्षुः दर्ता उच्लीन्द्रम् इव सप्तदिनानि सप्त वर्षोः महीन्द्रम् अनग एककरे सलीलं क्रीडन् वने निशाकररश्मि गौर्यां रासोन्मुखः कलपदायथ मूर्छितेन उद्दीपित स्मररुजां व्रजभृत्वधूनां हर्तुः हरिष्यति शिरः धनदानुगस्य ये च प्रलम्बकर दुर्धर केशी अरिष्ठ मल्ल इव कंस यवनाः कुजपौण्ड्रकाद्याः अन्ये च शाल्वकपिव भल्वल दन्तवक्त्र सप्त उच्च शम्बर विदूरत रुक्मिमुख्याः एवामृदे समितिशालिनः आत्तचापाः काम्भोज मत्स्य कुरु कैकय सृञ्जयाद्याः यास्यन्ति अदर्शनम् अलं बलपार्थ भीम व्याजाह्वयेन हरिणा निलयं तदीयं कालेन मीलितधियामवमृश्य नृणां तोकायुषां स्वनिगमः बत दूरपारः आविर्हितस्तु अनुयुगं सहि सत्यवत्यां वेदद्रुमं विटपशः विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निष्ठितानां पूर्भिः मयेन विहिताभिः अदृश्यतूर्भिः लोकान् घ्नताम् अतिविमोहम् अतिप्रलोभं वेषं विदाय बहुभाष्यत औपधर्म्यं यर्हि
आलयेषु अपि सतां न हरेः कथा स्युः पाखण्डिनः द्विजजनाः वृषला नृदेवाः स्वाहा स्वदा वषट् इति स्म गिरः न यत्र शास्ता भविष्यति कलेः भगवान् युगान्ते सर्गे तपो अहं ऋषयः नव ये प्रजेशाः स्थाने च धर्म मखं मख मनु अमर अवनीशाः अन्ते तु अधर्महर मन्युवश असुर आद्याः माया विभूतये इमाः पुरुषक्तिबाजः विष्णोः नु वीर्यगणानां कथमो अर्हति इह यः पार्थिवानि अपि कविः विममे रजांसि चस्कम्बयः स्वरंहसा अस्खलता त्रिपृष्ठं यस्मात् त्रिसाम्य सदनात् उरुकम्पयानं न अन्तं विदामि अहम् अमी मुनयः अग्रजाः ते मायाबलस्य पुरुषस्य कुतो अपरे ये गायन् गुणान् दशशत आनन आदिदेवः शेषः अधुनापि सम् अवस्यति न अस्य पारं येषां स एव भगवान् दययेत् अनन्तः सर्वात्मना आश्रितपदः यदि निर्वलीकं ते दुस्तरामतितरन्ति च देवमायां न येषां मम अहम् इति दीहि श्वशृगालभक्ष्ये वेद अङ्ग परमस्य हि योगमायां यूयं भवश्च भगवान् तदैत्यवर्यः पत्नी मनोः स च मनुश्च तदात्मजाश्च प्राचीनबर्हिः ऋभुः अङ्ग उत ध्रुवश्च इक्ष्वाकुः ऐलमुचुकुन्द विदेहगादिः रघु अम्बरीषसगराः गयनाहुषाद्याः मान्दाता अलर्क शतधन्व अनुरन्ति देवा देवव्रतः बलिः अमूर्तिरयः दिलीपः सौबरी उतंग शिबी देवल पिप्पलाद सारस्वतः उद्धव पराशर भूरिषेणः ये अन्ये विभीषणः हनुमत् उपेन्द्र दत्त पार्थ अरिष्टिषेण विदुर श्रुतदेववर्याः ते वै विदन्ति अतितरन्ति च देवमायां स्त्रीशूद्रहूण शबर अपि पापजीवाः यदि अद्भुत क्रमपरायणशीलशिक्षाः तिर्यग्जना अपि किमु श्रुतधारणा ये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सतसतः परम् आत्मतत्त्वं शब्दो न यत्र पुरुखारकवान् क्रियार्थः मायापरैति अभिमुखे च विलज्जमाना तद्वै पदं भगवतः परमस्य पुंसोः ब्रह्मेति यद्विदुः अजस्र सुखं विशोकं सद्रियं नियम्य यतयः यम् अकर्तहेतिं जह्युः स्वराडिव निपानकनित्रम् इन्द्रः स श्रेयसामपि विभुः भगवान् यतो अस्य भावस्वभावविहितस्य सतः प्रसिद्धः देहे स्वधातु विगमे अनुविशीर्यमाणे व्योम इव तत्र पुरुषः न विशीर्यते अजः सो अयं ते अभिहितः तात भगवान् विश्वभावनः समासेन हरेः न अन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवता उदितं संग्रहो अयं विभूतीनां त्वम् एतद् विपुलीकुरु यथा हरौ भगवती नृणां भक्तेः भविष्यति सर्वात्मने अखिल आधारे इति संकल्प्य वर्णय मायां वर्णयतः मुष्य ईश्वरस्य अनुमोदतः शृण्वतः श्रद्धया नित्यं मायया आत्मा न मुह्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारदसंवादे सप्तमोऽध्यायः। श्रीहरये नमः। अष्टमोऽध्यायः। राजोवाच ब्रह्मणा चोदितो ब्रह्मन् गुण आख्याने अगुणस्य च यस्मै यथा प्राह नारदो देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं वेदविदां वर हरेः अद्भुतवीर्यस्य कथा लोकसुमङ्गलाः कथयस्व महाभाग यथा अहम् अखिलात्मनि कृष्णे निवेश्य निस्सङ्गं मनः त्यक्षे कलेवरं
शृण्वतः श्रद्धया नित्यं गृणतश्च स्वचेष्टितं कालेन न अतिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहं दुनोति शमलं कृष्णः सलिलस्य यथा शरत् दौतात्मा पुरुषः कृष्ण पादमूलं न मुञ्चति मुक्तं सर्वपरिक्लेशः पान्तः स्वशरणं यथा यद् अदातुम् अथो ब्रह्मन् देह आरम्भः अस्य धातुभिः यदृच्छया हेतुना वा भवन्तः जानते यथा आसीत् यद् उदरात् पद्मं लोकसंस्थानलक्षणं यावान् अयं वै पुरुष यत् अवयवैः पृथक् तावान् असौ इति प्रोक्तः संस्था अवयवान् इव अजप्सृजति भूतानि भूतात्मा यद् अनुग्रहात् ददृशेयेन तद्रूपं नाभिपद्मसमुद्भवः स चापि यत्र पुरुषः विश्वस्थिति उद्भव अप्ययः मुक्त्वा आत्मा मायां मायेशः शेते सर्वगुहाशयः पुरुष अवयवैः लोकाः सपालाः पूर्वकल्पिताः लोकैः अमुष्य अवयवाः सपालैः इति शुश्रुव यावान् कल्पो विकल्पो वा यथा कालो अनुमीयते भूत भव्य भवच्छब्द आयुः मानं च यत् सतः कालस्य अनुगतिः या तु लक्ष्यते अन्वी बृहति अपि यावत्यः कर्मगतयः यादृशीः द्विजसत्तम यस्मिन् कर्मसमावायः यथा येन उपगृह्यते गुणिनां चैव परिणामम् अभीप्सतां भूपाताल ककुव्योम ग्रहनक्षत्रभूभृतां सरित्समुद्रद्वीपानां सम्भवश्च एतद् ओकसां प्रमाणम् अण्डकोशस्य ब्राह्म आभ्यन्तरभेदतः महतां च अनुचरितं वर्णाश्रमविनिश्चयः युगानि युगमानं च धर्मो यश्च युगे युगे अवतार अनुचरितं यद् आश्चर्यतमं हरेः नृणां साधारणो धर्मः स विशेषश्च यादृशाः श्रेणीनां राजर्षीणां च धर्मः कृष्णेषु जीवितां तत्त्वानां परिसङ्ख्यानं लक्षणं हेतुलक्षणं पुरुष आराधनविधिः योगस्य आध्यात्मिकस्य च योगेश्वर ऐश्वर्यगतिः लिङ्गभङ्गस्तु योगिनां वेद उपवेद धर्माणाम् इतिहासपुराणयोः संप्लवः सर्वभूतानां विक्रमः प्रतिसंक्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः यश्च अनुशायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यथा आत्मतन्त्रः भगवान् विक्रीडति आत्ममायया विसृज्य वा यथा मायाम् उदास्ते साक्षिवद् विभुः सर्वमेतच्च भगवन् पृच्छते मे अनुपूर्वशः तत्त्वतो अर्हसि उदाहर्तुं प्रपन्नाय महामुने अत्र प्रमाणं हि भवान् परमेष्टि यथा आत्मभूः परे च इह अनुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतं न मे असवः परायन्ति ब्रह्मन् अनशनाद् अमी पिबतो अच्युत पीयूषम् अन्यत्र कुपिताद्विजात् सूत उवाच स उपामन्त्रितः राज्ञा कथयामि इति सत्पतेः ब्रह्मरातः वृषं प्रीतः विष्णुरातेन संसदि प्राह भागवतं नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्प उपागते यद्यत्परि चित् ऋषभः पाण्डूनाम् अनुपृच्छति आनुपूर्व्येण तत्सर्वम् आख्यातुम् उपचक्रमे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे प्रश्नविधिः नाम अष्टमोऽध्यायः। श्रीहरये नमः। अथ नवमोऽध्यायः। श्रीशुक उवाच आत्ममायामृते राजन् परस्य अनुभवम् आत्मनः न घटेत अर्थसम्बन्धः स्वप्नद्रष्टुः इव अञ्जसा बहुरूप इव आभाति मायया बहुरूपया रममाणो गुणेषु अस्याः मम अहम् इति मन्यते।
यर्हि वाव महिम्नि स्वे परस्मिन् कालमाययोः रमेत गतसम्मोहः त्यक्त्वा उदास्ते तदा उभयम् आत्मतत्त्वविशुद्ध्यर्थं यदाह भगवान् ऋतं ब्रह्मेण दर्शयन् रूपम् अव्यलीकव्रत आदृतः स आदिदेवः जगतां परो गुरुः स्वधिष्ण्यमास्थाय शुश्रूषया ऐच्छत तां न अद्य गच्छत् दृशम् अत्र सम्मतां प्रपञ्चनिर्माणविधिः यया भवेत् स चिन्तयन् द्वयक्षरम् एकदा अम्बसि उपाशृणोत् द्विगदितं वचो विभुः स्पर्शेषु यत् षोडशम् एकविंशं निष्किञ्चनानां नृप यद्धनं विदुः निशम्य तद्वक्तृ दिदृक्षया दिशो विलोक्य तत्र अन्यद् अपक्ष्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्हितं तपसि उपादिष्ट इव आददे मनः दिव्यं सहस्र अब्दम् अमोघदर्शनः जित अनिलात्मा विजित उभय इन्द्रियः अतप्यत स्म अखिललोकतापनं तपः तपीयान् तपतां समाहितः तस्मै स्वलोकं भगवान् सभाजितः सन्दर्शयामास परं न तेत्परं व्यपेतसङ्क्लेशविमोहसाध्वसं स्वदृष्टवद्भिः विबुधैः अभिष्टुतं प्रवर्तते यत्र रजस्तमः तयोः सत्त्वं च मिश्रं न च काल विक्रमः न यत्र माया किमुत अपरे हरेः अनुव्रता यत्र सुर असुरार्चिताः श्यामावदाताः शतपत्रलोचनाः पिशङ्गवस्त्राः सुरुचः सुपेशसः सर्वे चतुर्भागवग उन्मिषन्मणि प्रवेकनिष्खाभरणाः सुवर्चसः प्रवालवैढूर्यममृणालवर्चसः परिस्फुरत्कुण्डलमौलिमालिनः भ्राजिष्णुभिः यः परितः विराजते लसद्विमान आवलिभिः महात्मना विद्योतमानः प्रमदोत्तमाद्युभिः स विद्युत् अभ्र आवलिभिः यथा नभः श्रीः यत्र रूपिणी उरुगायपादयोः करोति मानं बहुधा विभूतिभिः प्रेङ्कंशिताया कुसुमाकर अनुगैः विगीयमाना प्रियकर्म गायति ददर्श तत्र अखिलसात्वतां पतिं श्रियपतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रबल अर्कणादिभिः स्वपार्श्वदमुख्यैः परिसेवितं विभुं भृत्यप्रसाद अभिमुखं दृग् आसवं प्रसन्नहासौ अरुणलोचन आननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अध्यर्हणीय आसनमास्थितं परं वृतं षोडशपञ्चशक्तिभिः युक्तं भगैः स्वैः इतरत्र च अध्रुवैः स्वयेव दामन् रममाणमीश्वरं तद्दर्शन आह्लाद परिप्लुत अन्तरः हृष्यत्तनुः प्रेमभर अश्रुलोचनः ननामपादाम्बुजमस्य विश्वसृक् यत्पारमहंस्येन पथा अधिगम्यते तं प्रीयमाणं समुपस्थितं तदा प्रजाविसर्गे निजशासन अर्हणं बभाषयेश स्मितशोचिषा गिरा प्रियप्रियं प्रीतमनाकरे स्पृशन् श्रीभगवानुवाच त्वया अहं तोषितः सम्यक् वेदगर्भसिसृक्षया चिरं वृतेन तपसा दुस्तोषः कूटयोगिनां वरं वरय भद्रं ते वरेशं माम् अभिवाञ्छितं ब्रह्मन् श्रेयः परिश्रामः पुंसो मद्दर्शन अवधिः मनीषित अनुभावो अयं मम लोकावलोकनं यद् उपश्रुत्य रहसि चकर्त परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्मा अहं तपसः अनग सृजामि तपसा एव इदं ग्रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः ब्रह्मोवाच भगवन् सर्वभूतानाम् अध्यक्षः अवस्थितो गुहां वेद हि अप्रतिरुद्धेन प्रज्ञानेन चिकीर्षितं तथापि नाथमानस्य नाथय नातितं
पर अवरे यथा रूपे जानीयां ते तु अरूपिणः यथा आत्ममाया योगेन नानाशक्ति उपबृंहितं विलुम्पन् विसृजन् गृह्णन् बिभ्रत् आत्मानमात्मना क्रीडसि अमोघसङ्कल्प ऊर्णनाभिः यथा ऊर्नुते तथा तद्विषयान् देहि मनीषा मयि माधव भगवन् शिक्षितम् अहं करवाणि हि अतन्द्रितः न ईहमानः प्रजासर्गं बध्येयं यद् अनुग्रहात् यावत् सखा सख्युः इव ईशते कृतः प्रजाविसर्गे विभजामि भो जनम् अविक्लवः ते परिकर्मणि स्थितः मामे सम् उन्नद्धमदः अजमानिनः। श्री भगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं स रहस्यं तद् अङ्गं च गृहाण गदितं मया यावान् अहं यथा भावः यद्रूपगुणकर्मकः तथैव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अहमेव आसम् अग्रे न अन्यत् यत् सदसत्परं पश्चात् अहं यद् एतच्च यो अवशिष्येत सो अस्मि अहं ऋते अर्थं यत् प्रतीयेत न प्रतीयेत च आत्मनि तद्विद्यात् आत्मनो मायां यथा आभासो यथा तमः यथा महान्ति भूतानि भूतेषु उच्चावचेषु अनो प्रविष्टानि अप्रविष्टानि तथा तेषु न तेषु अहं एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुना आत्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा एतत् मतं समातिष्ठ परमेण समाधिना भवान् कल्पविकल्पेषु न विमुह्यति कर्हिचित्। श्री शुक उवाच सम्प्रदिश्य एवम् अजनः जनानां परमेष्टिनं पश्यतस्तस्य तद्रूपम् आत्मनो निरुणत् हरिः अन्तर्हिते इन्द्रियार्थाय हरये विहित अञ्जलिः सर्वभूतमयो विश्वं ससर्ज इदं सपूर्ववत् प्रजापतिधर्मपतिः एकदा नियमान् यमान् भद्रं प्रजानाम् अवच्छिन्न आतिष्ठत् स्वार्थकाम्यया तं नारदः प्रियतमः रिक्तादानम् अनुव्रतः शुश्रूषमाणः शीलेन प्रश्रयेण दमेन च मायां विविदिशन् विष्णोः मायेशस्य महामुनिः महाभागवतः राजन् पितरं पर्यतोषयत् तुष्टं निशाम्य पितरं लोकानां प्रपितामहं देवर्षिः परिपप्रच्छ भवान् यन्मां अनुपृच्छति तस्मै इदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राह प्रीतः पुत्राय भूतकृत्। नारदः प्राह मुनये सरस्वत्याः तटे नृप ध्यायते ब्रह्म परमं व्यासाय अमिततेजसे यद् उत अहं त्वया पृष्टः वैराजात् पुरुषात् इदं यदा आसीत् तद् उपाख्यास्ये प्रश्नान् अन्यांश्च कृष्णशः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः। श्रीहरये नमः। अथ दशमोऽध्यायः। श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तर ईश अनुकथा निरोधो मुक्तिः आश्रयः दशमस्य विशुद्ध्यर्थं नवानाम् इह लक्षणं वर्णयन्ति महात्मानः श्रुतेन अर्थेन च अंजसा भूतमात्रा इन्द्रियधियां जन्म सर्ग उदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्गः पौरुषस्मृतः स्थितिः वैकुण्ठविजयः पोषणं तद् अनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः अवतार अनुचरितं हरेः च अस्य अनुवर्तिनां सताम् ईशकथाः प्रोक्ताः नानाख्यान उपबृंहिताः निरोधो अस्य अनुशयनम् आत्मनः सहशक्तिभिः मुक्तिः हित्वा अन्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्च अध्यवसीयते स आश्रयः परं ब्रह्म परमात्मा इति शब्दते यो अध्यात्मिको अयं पुरुषः सः असौ एव इव दैविकः यः तत्र उभयविच्छेदः पुरुषः हि आदिभौतिकः एकतर अभावे यदा न उपलभामहे त्रितयं तत्र यः वेद स आत्मा स्व आश्रयः पुरुषो अण्डं विनिर्विद्य यदा असौ स विनिर्गतः आत्मनो अयनम् अन्विच्छन्
अपोस्राक्षित शुचिः तासु अवात्सीत् स्वसृष्टासु सहस्र परिवत्सरान् तेन नारायणो नाम यद् आप पुरुष उद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यद् अनुग्रहतः सन्ति न सन्ति यद् उपेक्षया एको नानात्वम् अन्विच्छन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवः मायया विसृजत्रिधा अधिदैवम् अथ अध्यात्मम् अधिभूतम् इति प्रभुः यथा एकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महान् असुः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपान अन्तम् अपानन्ति नरदेवम् इव अनुगाः प्राणेन क्षिपता क्षुत्रुट् प्राणेन क्षिपता शुत्रुड् अन्तरा जायते प्रभोः पिपासतः जक्षतश्च प्राङ्मुखं निरविद्यत मुखतस्थालुः निर्भिन्नं जिह्वा तत्र उपजायते ततो नानारसः जज्ञे जिह्वयायो अधिगम्यते विवक्षोः मुखतः भूम्नः वह्निवाग् व्याहृतं तयोः जले वैतस्य सुचिरं निरोधः समजायत नासिके निरभिद्येतां दोदूयति नभस्वती तत्र वायुः गन्धवः ग्राणो नसि जिगृक्षतः यदा आत्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने हि अक्षिणी तस्य ज्योतिः चक्षुः गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनः तद् जिगृक्षतः कर्णौ च निरभिद्येतां दिशः श्रोत्रं गुणग्रहः वस्तुनः मृदु काठिन्य लघु गुरु उष्ण शीततां जिगृक्षतस्तु त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र च अन्तर्बहिः वात त्वचा लब्धगुणो वृतः हस्तौ रुरुहुतुः तस्य नानाकर्मचिकीर्षया तयोस्तु बलम् इन्द्रश्च आधानम् उभय आश्रयम् गीतं जिगीषतः पादौ रुरुहाते अभिकामिकां पद्भ्यां जज्ञे स्वयं हव्यं कर्मभिः क्रियते नृभिः निरभिद्यत शिष्णः वै प्रजा आनन्द अमृतार्थिनः उपस्थ आसीत कामानां प्रियं तत् उभय आश्रयम् उत्सिसृक्षोः दातुम् अलं निर्भिद्यत वै गुदं ततः पायुः ततो मित्रः उत्सर्ग उभयाश्रयः आसिसृक्षोः पुरपुर्याः नाभिद्वारम् अपानतः तत्र अपानः ततो मृत्युः पृथक्त्वम् उभय आश्रयम् आदित्सोः अन्नपानानाम् आसन् कुक्षि अन्त्रनाड्यः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिः तदा आश्रये निदिध्यासः आत्ममायां हृदयं निरभिद्यत ततो मनः ततश्चन्द्रः सङ्कल्पकाम एव च त्वक्चर्म मांसरुधिर मेदो मज्जा अस्थिधातवः भूमि अप् तेजोमया सप्त प्राणः व्योम अम्बुवायुभिः गुणात्मकानि इन्द्रियाणि भूतादि प्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिः विज्ञानरूपिणी एतद् भगवतः रूपं स्थूलं ते व्याकृतं मया मह्यादिभिश्च आवरणैः अष्टभिः बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमुनि भगवत् रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः स वाचकतया भगवान् ब्रह्मरूपदृक् नामरूपक्रिया दत्ते सकर्म अकर्मक परः प्रजापतीन् मनोन् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याद्र असुरगुह्यकान् किन्नर अप्सरसो नागान् सर्पान् किंपुरुष उरगान् मातृरक्ष पिशाचांश्च प्रेतभूतविनायकान् कुष्माण्ड
उन्मादवेताळान् यातु दानान् गृहानपि खगान् मृगान् पशून् वृक्षान् गिरीन् नृप सरीसृपान् द्विविधाः चतुर्विधाः ये अन्ये जलस्थलनभौकसः कुशल अकुशलाः मिश्राः कर्मणां गतयः स्तु इमा सत्त्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्रापि एक एकेशः राजन् विद्यन्ते गतयः त्रिधा यदा एकतरः अन्याभ्यां स्वभाव उपहन्यते स एव इदं जगत् आत्मा जगद्दाता भगवान् धर्मरूपदृक् पुष्णाति स्थापयन् विश्वं तिर्यङ् नरसुरात्मभिः ततः कालाग्निः रुद्रात्मा यत् सृष्टम् इदम् आत्मनः सन्नियच्छति कालेन घन अनीकमिव अनिलः इत्थम्भावेन कथितः भगवान् भगवत्तमः न इत्थम्भावेन हि परं द्रष्टुम् अर्हन्ति सूरयः न अस्य कर्मणि जन्मादौ परस्य अनुविधीयते कर्तृत्वप्रतिषेधार्थं मायया आरोपितं हि तत् अयं तु ब्रह्मणः कल्पः स विकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षण विग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्मं कल्पम् अतो शृणो शौनक उवाच यदाहनो भवान् सूत क्षत्था भागवतोत्तम चचार तीर्थानि भुवः त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेः तस्य संवादो अध्यात्मसंश्रितः यद्वा स भगवान् तस्मै पृष्टः तत्त्वम् उवाचः ब्रूहि नः तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैव आगतवान् पुनः सूत उवाच राज्ञा परीक्षिता पृष्टः यद् अवोचत् महामुनिः तद्वः अभिदास्ये शृणुत राज्ञः प्रश्न अनुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानवर्णनं नाम दशमोऽध्यायः इति द्वितीयस्कन्धः समाप्तः। श्रीहरये